अर्चकाः स्म इति उक्तवान्। भवतां वयस्याः कस्मिंश्चित् विभागे आसन्। जी। महोदयम् अत्रत्याः किं वीरभद्र महोदय स्वर्गवासः जातः इति श्रूयते। ते इदानीमपि तत्रैव पाठयन्ति, क्वचित् अन्यत्र गताः। बुशहर् इत्यस्य केचन बुशहर् वास्तव्याः आसन्। भवता न स्मर्यते? न स्मर्यते स्वामी चरण, इदानीं न स्मर्यते। अच्छा, किञ्चित् त्रिपुरा रहस्यम् इत्यस्मात् श्राव्यताम्। जी। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं पटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् द्व्यष्टचतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराजसहितं वन्दे गुरुर्मण्डलं मातः श्रीत्रिपुरे परात्परतरे देवी त्रिलोकी महा सौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवर्णोज्ज्वलाम् उद्यद्भानुसहस्रनूतनजपापुष्पप्रभं ते वपुः स्वान्ते मे स्फुरतु त्रिकोणनिलयं ज्योतिर्मयं वाङ्मयम्। अष्टमोऽध्यायः प्रारभ्यते। एवं प्रियावचः श्रुत्वा ज्ञात्वा तत्त्वं महेशितुः त्रयीपुरं चिन्मयं हेम लेखावाक्येन निश्चितम् आश्वस्तचित्तस्त्रिपुरां गुणरूपां महेश्वरीं ज्ञात्वा गुरुभ्यः परमां महेश्वर्यविभावितः तामेकभावानुगतो हेम चूडो भवदृढम् एवं परोपासनेन व्यतीयुः केऽपि मासकः त्रिपुरा परमेशानि प्रसादमकरोद्धृति विषयाद्विमुखं चित्तं विचारपरमं बभौ एतावद्दुर्लभं लोके परानुग्रहमन्तरा विचारप्रवणं चित्तं यनमुख्यं मोक्षकारणम् राम यावन्न जायेत विचारपरमं मनः न तावत् श्रेयसा योग उपादानां शतैः क्वचित्। हारितः भगवान् रामं परशुरामं ज्ञापयति। जी जी। हे राम, भगवान् हारितः परशुरामं ज्ञापयति। जी। अदभूयः सः कस्मिंश्चित् दिने रहसि वैतया संगतः प्रिययात्यन्त विचार परमानसः आयान्तं स्वनिकेतं तं दूरात् कान्तं ददर्श सा उत्थाय तं समानीय स्वासने विनिवेश्य च। पादप्रक्षालनाद्यैस्तं पूजयित्वा यथाविधि प्रोवाच मृतनिष्यन्द सुन्दरं परमं वचः प्रेष्ठ त्वामद्य पश्यामि चिराय ननु ते वपुः
नीरुजं कच्चिदासीद् वै यतो रोगास्पदं वपुः तन्मामा चक्ष्ववृत्तान्तं यतो नाहं स्मृता त्वया ननु माम समालोक्य चाप्रभाष्यः कदापि ते नात्यगाद दिनभागोऽपि तदेवं कुत आस्थितं मन्येऽहं मे अनभिमते वर्तनं नहि वर्त्मनि स्वप्ने वापि कुतोऽन्यत्र कुत एवम् अभूत् वद कथं रात्रिस्त्वया नीता चैकापि युगसंहिता विना मां च क्षणोऽप्येको युगकल्पासु दुस्सह इत्युक्त्वा सा मम समाश्लिष्य खिन्नेवाभूत् क्षणं ततः सोऽपि प्रिया समाश्लिष्टो नेषदविकृतिमाययौ प्राह प्रिये न मामेवं विमोहयितुम् अर्हसि ज्ञाता मयासि सुदृढं नास्ति ते शोककारणं परावरज्ञा त्वं धीरा मोहस्त्वां वै कथं स्पृशेत् तत्त्वां प्रष्टुं समायातो यत्तद्वक्ष्यामि संशृणु यत वा प्राग स्ववृत्तं कथितं तत् स्फुटं मे समीरयः का सा ते जननी प्रोक्ता सखी वा तत्पतिश्च कः पुत्राद्यापि च के मम वाते क्व संवदः न तन्मया सुविदितं न तन्मन्ये मृषोदितं किन्तु त्वया निगदितं व्यपदेशेन सर्वथा तदविविच्य प्रकथय यथा ज्ञास्ये त्वहं स्फुटम् अहं त्वां सुप्रसन्नोऽस्मि छिन्दि मे हृदि संशयम् एवं मुक्ता हेमलेखा प्रसन्नवदने क्षणा मत्वा सुनिर्मलधियं परानुग्रहसंयुतम् नूनमेषोऽतिविमुखो विषयेभ्योऽतिधैर्यतः विष्णुशक्त्या महेशान्या फलितः पुण्यसञ्चयः कालः प्रबोधने चायं बोधयामि ततस्त्विमं नाथ ते अहो महाभाग्यं प्राप्तमीश कृपावशात् अन्यथा नैव विषयः वैरस्यं पश्यति क्वचिद एतल्लक्षणमीशस्य अनुग्रहे ज्ञेयमादितः भोगवैरस्यम् अपरं विचारप्रवणं मदः अन्तते सम्प्रवक्ष्यामि वृत्तिं प्रोक्तां सदात्मनः पराचित्तिर्मे जननी सखी बुद्धिर्मता मम अविद्या त्वसती सोक्ता यया बुद्धिः सुसङ्गतः अध्यायः अविद्यायास्तु सामर्थ्यं लोके स्पष्टं विचित्रितं यदरज्जौ सर्पमाभास्य महाभीतिं प्रयच्छति महामोहस्तु तत्पुत्रो मनस्तस्य सुतो भवद तस्य पत्नी कल्पना स्यात् तत्सुतः पञ्च ये भवन्
ज्ञानेन्द्रियाणि ते पञ्च तत्स्थानं गोलकं भवेत् विषयाणां प्रमोषस्तु संस्कारो मनसो भवेत् तदभोगः स्वप्नभोगः स्यात् कल्पनाया स्वसातु या महाशना भवेदाशा तस्य यौ तनुजा बुभौ क्रोधो लोभश्च तावुक्तौ तत्पुरन्तु शरीरकम् मम यस्तु महामन्त्रः स्वरूपस्फुरणं हि तत्। अध्यायः ये कः श्लोकः? प्राणप्रचारः सम्प्रोक्तो श्लोक संख्या क्या मनसस्तु है? प्रियः सखा कान्ताराद्यास्तु नरका एवं सर्वं प्रकीर्तितम्। क्या उच्यताम्? मया बुद्धे संगमस्तु समाधिरविधीयते मनमातृलोक संप्राप्तिर्मोक्षः प्रिय उदाहृतः एवं प्रोक्ता स्ववृत्तान्ता त्वमप्येवं विधो ननु तदयुक्त्यै तत् सुविज्ञाय परं श्रेयः समाप्नुहि। ओम जय जय श्रीमद् ज्ञानखंडे हेमचूडोपाख्याने अष्टमोल्लासः। अद्य के.वी. कृष्णन जी नागत प्रणमामि। आगत भवन्तु। ये पुरा द्वितीये अध्याये आसीत् यदानीं हेमलता कथयति स्म मम काचित् मम माता बाल्यावस्थायां मम क्रीडनाय काचित् सखी ध्वनि नायाति स्वामी चरणां पुनः पुनः काचित् सखीं दत्तवती सा च सती सा सखी इदानीम् आगच्छति। ध्वनि तो आगच्छति। ध्वनि आगच्छति। मम वाणी श्रूयते किम्? न आगच्छति स्वामीजी। तो सा सती असत्याः कयाचित् वारधुष्या संसर्गेण दूषिता तेन सा कस्मैचित् विटं काचित् कश्चित् केनचित् विटेन सहेलगदा तेन तस्य पञ्चसूनवः उत्पन्नाः तस्य पञ्चस्थानानि अभूवन् तत्सर्वं कथानकं यत् पुरा आसीत् तृतीये चतुर्थे अध्याये तस्य पारमार्थिकं रहस्यम् इदानीम् उक्तम्। अष्टमः संपूर्णं नवमोऽध्यायः। सप्तमोऽध्यायः अष्टमः भवता अधीतम्। अष्टमः अधीतं। नवमोऽध्यायः। नवमः किम् अन्तिमः भवति? संसाराख्यायिका विवरणम् श्रीमद्भगवद्भागवते भवाकविवर्णनं भवति
तद्वदेव अस्य अन्तिमः भागः किञ्चित् नवमभागः किञ्चित् सूक्ष्मेक्षिकया अध्येयम्। तो कासाते जननी प्रोक्ता सखी वा तत्पतिशकः तत्पुत्राद्या अपि च के मम वाते क्व सम्मदा। पुरा यत् तृतीये अध्याये भवता प्रोक्तं तव या मम माता क्रीडनाय काचित् सखीं दद्युः, सा सखी का तव जननी का, और तस्याः सा च असत्संगेन असत्याः संसर्गेण दूषिता। तस्याः सख्युः पतिः कः, तस्य पुत्रः के, अस्य पारमार्थिकं रहस्यम् इदानीं वद। न तनया सुविदितं न तन्मन्ये मृषोदितं, किन्तु त्वया निगदितं व्यपदेशेन सर्वशः। ये यत् त्वया प्रोक्तं पृच्छति राजा स्वभार्यां हेमलतां पृच्छति, यत्त्वया न तनया न तु अनया सुविदितं न तन्मन्ये विशोधितं, तत्त्वया मिथ्या मृषा भाषणं कर्तुं न शक्यते, न त्वया कृतं। तो यत्त्वया एतावता प्रोक्तं तस्य कश्चित् निगूढं रहस्यं वर्तते, तत् मत्कृते ज्ञापय। एवमुक्ता हिमलेखा प्रसन्नवदनेक्षणा मत्वा निर्मलधियं परानुग्रह संयुतं। परानुग्रह श्रोतारः सर्वेऽपि आसन्। हेमलताया पतिः तस्य हेमचूडस्य भ्राता, तस्याः ननान्दा भगिन्यः सर्वेपि परिवारजनाः तत्र शृण्वन् तो परानुग्रह संयुतं ये मत्वासु निर्मलधेयं परानुग्रह संयुतं पराया त्रिपुराया अनुग्रह युतं अनुग्रह शक्त्या ये हेमलता ज्ञापयितुं समारभत। कालप्रबोधने चायं बोधयामि ततस्त्रियं नाथ तेहो महाभाग्यं प्राप्तमीश कृपावशात्। इदानीं तस्य पारमार्थिकं रहस्यं प्रबोधनाय समयः सम्प्राप्तः। इदानीम् अहं मम जननी का आसीत्, मम सखी का आसीत्, तस्याः पतिः कः आसीत्, तस्य सूनवः कानि के अभूवन्, तत्सर्वम् इदानीम् अहं ज्ञापयामि। नाथ ते हो महाभाग्यं, हे नाथ तव महाभाग्यं प्राप्तमीश कृपावशात्। यत् एवं ईश्वरस्य कृपया तव ईदृशी मतिः जाता यत् आख्यायिकायाः पारमार्थिकं रहस्यं त्वया अधिगमिष्यते, त्वया अधिगन्तुम् अभीप्स्यते। यतोऽयं बोधने कालस्ततः समत्वा प्राह इति शेषः। अन्यथा नैव विषयवैरस्यं पश्यति क्वचित्, एतत् लक्षणमीशस्य अनुग्रहे ज्ञेयमादितः। विषयस्य वैराग्यं कोऽपि न पश्यति। तत्र उक्तम् उपनिषत्सु पराञ्चिखानि व्यतिरणे स्वयंभू तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरः प्रत्यगात्मानम् ऐक्षत् आवृत्य चक्षुरमृतत्वमिच्छन्। तो एतत् लक्षण तत्सर्वम् ईशस्य अनुग्रहेणैव भवति। कश्चिद्धीरः अर्थात् कश्चित् ईश्वरेण अनुगृहीतः विरलः पारमार्थिकं रहस्यम् अधिगन्तुम् इच्छति। भोगवैरस्यमपरं विचारप्रवणं मनः हन्तते सम्प्रवक्ष्यामि वृत्तिं प्रोक्तां सदात्मनः। भोगवैरस्यम् अपरं विचारप्रवणं मनो हि द्विविधं प्रोक्तं शुद्धं च अशुद्धमेव च। अशुद्धं कामसङ्कल्पः शुद्धं कामविवर्जितः। शुद्धं कामविवर्जितम्। तो भोगवैरस्यं यद्मनं भवति, भोगवैरस्यानन्तरं विचारप्रवणं मनः अर्थात् शुद्धः मनः उत्पद्यते। हन्तते सम्प्रवक्ष्यामि वृत्तिं प्रोक्तां सनातन। तो इदानीम् ईश्वरानुग्रहात् तव मनसि मनः शुद्धः, अतः त्वं पारमार्थिकं रहस्यम् अधिगन्तुम् अधिकृतः। तर्हि एव मया इदानीं व्याख्यायते पराचितिर्मे जननी सखीर्बुद्धिमता मम। ये परा संवित् परा परचितिः, पराचितिः चितिः स्वतंत्रा
विश्वसिद्धि हेतु सा पराचितिः चित् शक्तिः मम माता आसीत्। तया एका हेमलता कथयति। हेमलता राज्ञै पुरा या आख्यायिका आसीत् तस्य पारमार्थिकं रहस्यं ज्ञापयति। मम जनी पराचितिः मम बुद्धिः सखी आसीत्। या क्रीडनाय या सखी मम मातुः दत्ता सा सखी बुद्धिरासीत्। यतो हि बुद्धौ निक्षिप्तेन प्रतिबिम्बेन बुद्धिः अदृश्यं बुद्धिः जडं भवति घटादिवत् परप्रकाशत्वात् प्रकाशत्वात् परप्रकाशत्वात् घटादिवत् जडः। तो सा बुद्धिः संसर्गाध्यासेन चैतन्यवत् व्यवहरति। तस्मिन् बुद्धौ सा बुद्धिः सखी अर्थात पराचितिः अस्यै जीव प्रमाता जीवः प्रमाता चिदाभासः तस्मै तस्मै अत्र दृष्टान्ते दार्ष्ट्रान्ते तस्यै बुद्धिरूपिणी सखीं दत्तवती। तो असति सा बुद्धिः कथं कलुषिता? असत्या असत्याः संसर्गेण सा बुद्धिः कलुषिता। असती आसीत् अविद्या। सा बुद्धिः अविद्यारूपो असत्याः संसर्गेण सा भ्रष्टा सुसंगता। अविद्याया सुसामर्थ्यं लोके स्पष्टं विचित्रतां यदरजौ रज्जौ सर्पमाभास्य महाभीतिं प्रयच्छति। तो सा सखी ये काचित् सरल हृदया शुद्धान्तःकरणा सुशीला सत्कुलोद्भवा सा कस्मैचित् न भीषयति। तस्याः कोऽपि कस्यापि अपकारः तया न क्रियते, किन्तु दुष्टायाः बहु अपकारः क्रियते। मंथरायाः सम्पूर्णम् अयोध्या साम्राज्यं विप्लावितं। मंथरा भवति बुद्धिः कलुषिता बुद्धिः। तो तस्मै अविद्यायाः सुसामर्थ्यं लोके स्पष्टं विचित्रितं। विद्यायाः सामर्थ्यम् ईदृशं भवति यत् तेन जगतः यद्रज्जौ सर्पमाभास्य महाभीतिं प्रयच्छति। अविद्यायाः ईदृशं सामर्थ्यं भवति यत् रज्जुशकले सर्पस्य भ्रान्तिं जनयित्वा तेन भीषयति। ये कस्य अविद्यायाः ईदृशं सामर्थ्यं। तो तस्याः अविद्यायाः सूनुः आसीत् महामोहः और तस्य महामोहस्य पुत्रः मनः। तस्य मनसः पत्नी कल्पना। मनः भवत्येव संकल्प विकल्पात्मकः। तो मनसः पुत्रः कल्पना स्यात् सुता पंच ये भवन्। तस्य मनसः पंच सुताः पुत्राः श्रोतत्वचक्षुजिह्वा रसना घ्राण इति पंच संख्याका अभूवन्। पंच किमासीत्? पंच तन्मात्रा अथवा पंचमवचन? पंच तन्मात्रा पंच इंद्रियाणि वा? इंद्रियाणि पंच इंद्रियाणि। ये मन रूप महामोहः मनसः पुत्रः कल्पना और तस्य पुत्रः महामोहस्य पुत्रः महामोहस्य पुत्रः कः आसीत्? अविद्यायाः पुत्रः महामोहः। महामोहस्य पुत्रः मनः मनसः यत्र न जाने को गतः क्वचित्। ये भवतां ग्रन्थः क्व गतः? ग्रन्थः वर्तते। ग्रन्थम् अवलोक्यताम्। बुद्धेः निर्मायः श्रद्धावरः
बुद्धे मुक्ति मया सम्मोह प्रमाह स्म गुरुः द्वितीयसुतः त्वगिन्द्रियं द्वितीयसुतः त्वगिन्द्रियं क्वचित् श्रोतेन्द्रियमाविश्य शृण्वन् सुमङ्गलम् ज्येष्ठसुतः श्रोत्रेन्द्रियं ज्येष्ठसुतः श्रोत्रेन्द्रियं द्वितीयसुतः त्वगिन्द्रियं तृतीयः चक्षुः श्लोक संख्या किमस्ति अन्तिमो घ्राणं क्रमात् श्लोक संख्या श्लोकसङ्ख्या किन्तु अध्याये सुमङ्गलम् श्रोत्रेन्द्रिय सप्तमध्यायस्य सप्तमध्यायस्य अष्टमध्यायस्य अष्टपञ्चाशत् अष्टमध्यायस्य अष्टपञ्चाशीति तमः श्लोकः 58 अष्टपञ्चाशत् 58 तत्र श्रोत्रेन्द्रियम् इति वर्तते ज्येष्ठसुतः श्रोत्रेन्द्रियम् प्रायः पंचमोऽध्यायः स्वामीजी अन्तिमः पंचमोऽध्यायः पंचमोऽध्याये वर्तते ज्येष्ठसुतः पञ्चमे तु आख्यायिका आसीत् तत्र श्रोत्रेन्द्रियाः त्वगे अष्टमे अष्टमे अध्याये श्रद्धा पौरुषं प्रयत्नः पौरुषात् पृष्ठ संख्या
सहस्रधनं पञ्चमोऽध्याये वर्तते तत्र पृथिव्याद्युत्पत्तिम् अदितिभावः कार्यमसादितर्केण सुबाधितम् भूमिरापो नलो वायुरिति तत्त्वचतुष्टयं प्रत्यक्षं मानसं सिद्धं पञ्चमं नहि विद्यते हाँ? ಇದು ಪುಟ ಸಂಖ್ಯಾ 92 यद्यप्यकृतं लोकम् आह कश्चिदिहागमः चार्वाकप्रक्रिया यद्यप्यकृतं लोकम् आह कश्चिदिहागमः तो मम माता चितिः इति चितिः को आसीत् तत्र शं प्रत्यक्षैरस्य जन्ममरणादिप्रवाहो संसिद्धः सनातनम् अबुध्यनुत्कर्तृकं चेत् तत्त्वदर्शनात् हिमान् उपासनं बहुविधम् अच्छा चितिः अस्माकं महेश्वरी शरीरी चेतन कर्तृ एन सेतु सृजेत अतः शरीरं करणं कार्ये ये पंचमे यस्य दृष्टान्तं वर्तते अत्र दार्ष्ट्रान्तम् देशकाल दृष्टान्तः वर्तते अत्र दार्ष्ट्रान्तः वर्तते चितिरेव महासत्ता सम्राज्ञी परमेश्वरी त्रिपुरा भासते यस्याम् अभिविन्नं विभिन्नवत् दर्शनगरं तत्रैकरूपं अस्मिन् समर्थः किञ्चित् मालिनी विजयम् अध्यक्ष्य ॐ श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं पटुकत्रयं पदयुगं दूतीक्रमं मण्डलं वीरान् द्व्यष्टचतुष्कषष्टिनवकं वीरावली पञ्चकं श्रीमन्मालिनीमन्त्रराजसहितं वन्दे गुरोर्मण्डलम् तत्र द्वैतस्य अद्वैतस्य द्वैताद्वैतस्य परमाद्वैत बाधकत्वाभावः अस्मिन् प्रसङ्गे प्रतिपादितम् आसीत् तेन परमाद्वैतदृष्ट्या न तु द्वैतस्य न तु अद्वैतस्य न तु द्वैताद्वैतस्य बाधः न भवति विरोधः न समायाति
तदनन्तरं सामारण्ये सादाशिवी स्थितिम् उक्त्वा तदनन्तरं शुद्धविद्या सदाशिवः ईश्वरः प्रकाशः तदनन्तरं स्वप्रकाशात्मनः परभैरवस्य वैचित्र्येण स्वसङ्कल्पवशात् शक्तिम् आसाद्य स एव शिवादि पृथिव्यन्तम् अन्तं रूपं बिभर्ति स्वयमेव बिभर्ति तत्र तस्यैव प्रभवात् एवं भवति संकल्पात् स्वातन्त्र्यशक्तिवशात् एवं भवति अतएव तत्र कश्चित् भेदादिप्रसङ्गः नास्ति अस्य नाम अस्मिन् शास्त्रे परमाद्वैत इति लिखितम् चितिप्रकाशो हि मालिन्यम् अवलम्बते अतस्तदा संवृतौसौ पश्चात् प्रकटरूपतः सप्रकाशात्मा चितिः कालकला जालजम्बालैः कालः भवति कालतः संकोचः कला भवति देशतः संकोचः एभ्यः कालकला जाल अस्य जम्बालैः आच्छन्नः यथा मणिः स्वप्रवेकरश्मिभिः निचुलितः आवृत्तः मणिः न प्रतीयते तस्य निचोल तस्य प्रवेकमात्रं तस्य प्रभामात्रम् अवलोक्यते एवमेव परमेश्वरः अतः तदा संवृतौसौ तदानीं स संवृतः आच्छन्नं मालिन्यम् अवलम्ब्य स्वप्रकाशात् चितिः स्वप्रकाशात्मा सन्नपि किंचित मालिन्यम् अवलम्बते अतः संवृतौसौ पश्चात् प्रकटरूपतः इदानीं स्व प्रकाशात्मना आविर्भवति तदानीं तस्य रूपः सुस्पष्टं भवति परमेश्वरस्य परभैरवस्य इति तस्यैव जिनिम्भेयं तथा त्वव्यपदेशिनी कलनैवास्य सा काचित् स्वरूपा मर्शनात्मिका तो एवं तस्यैव जृम्भनम् अर्थात् स्मारः उन्मीलनम् एव तथा त्वव्यपदेशिनी कलनैवास्य सा काचित् स्वरूपामर्शनात्मिका काचित् स्वरूपामर्शनात्मिका तस्य परभैरवस्य कलना एव ये तत्व वर्तते शिवयोगार्हमात्मानं यस्यात्मात्माभिमन्यते यतो वैचित्र्ययोगेन तथात्मानं समन्यते आत्मानं यस्य आत्माभिमन्यते शिवयोगार्ह यतो वैचित्र्ययोगेन तथात्मानं समन्यते शक्तिपातस्य तेनैव नवधात्र व्यवस्थितिः यः शिवयोगार्हम् आत्मानं यस्य आत्मा शिवयोगार्हं मन्यते वैचित्र्ययोगेन यः सः तथात्मानम् एव मन्यते एकस्तु शुद्धेन स्वसंविदाकारतया स्वप्रकाशात्मनः तथा रूपं मन्यते अपरः वैचित्र्ययोगेन वैचित्र्येण तादात्मापन्नः सन्नपि तथा स्वात्मानं स जानाति मन्यते शक्तिपातस्य तेनैवोक्ता नवधात्र व्यवस्थितिः तो तीव्रतम ये तंत्रसारे अस्माभिः अधीतं तीव्रः तीव्रतम तीव्रतरः तो तीव्रतरः तीव्रतमः मंद तीव्रः मंदः मंद मध्यः मंद और मंद तीव्रः मंद मध्यः एवं मंद मध्य तीव्र इति त्रिश्रीणां त्रिविध प्रकारेण नवधा व्यवस्थितिर्भवति शक्तिपातस्य तेन उक्ता नवधात्र व्यवस्थिति अन्यथा नेश्वरस्यास्ति रागो देशोऽथवा क्वचित् तो रागद्वेषेण कस्यचित् मंदः कस्यचित् मध्यः कस्यचित् तीव्रः एवं कथं भवति किमीश्वरे रागद्वेषः भवति कस्मैचित् स्व विशिष्टं सम्प्राप्य तस्मिन् तीव्रतरेण तस्य मोक्षः भवति कस्मैचित् मंदादिभिः अणु इत्यादि उपायेषु योजयति तो तत् कथ्यते यत्
अन्यथा न ईश्वरस्यास्ति रागद्वेषो तवा क्वचित् तेनैव अर्थात प्रपंच वैचित्र्य योगेन स तथा आत्मानं तथा मन्यते तेनैव हेतुकेन नवधा शक्तिपातः भवति अतएव नवविधः अत्र शक्तिपातः नवविधस्य अधिकारिणः ईश्वरस्य रागद्वेषः न भवति नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः येन क्वाप्येष नियतां स्वां शक्तिं पातयेद् विभुः अनिमित्तस्तथा चायं शक्तिपातो महेशतुः येन क्वापि एष नियतां स्वां शक्तिं पातयेत् यत् स्वशक्तिं यस्मिन् कस्मिंश्चति के यद् मंदानां कृते तीव्र शक्तिपातेन तेषाम् उद्धारः भवति मध्यानां कृते तीव्र मंद शक्तिपातेन तीव्र मध्यशक्तिपातेन वा येन यस्य यादृशेन शक्तिपातेन कृतकृत्यता भवति परमेश्वरः येन क्वापि एष नियतां स्वां शक्तिं पातयति अनिमित्तस्तथा चायं शक्तिपातो महेषु तो हि परमेश्वरस्य अधीनं सर्वं शक्तिपातः तो तत्र नियमः नास्ति यमैवैष विवृणुते तनुं स्वां तेनैव लभ्यते येषु आत्मा आत्मानं यस्य कृते आत्मानं ज्ञापयति तेनैव तस्य आत्मनः लाभः भवति साक्षात्कारः वा भवति तेन रागक्षयात् कर्म साम्यात् सुकृतगौरवात् मलपाकात् सुहृदयोगात् भक्तेर्भावाच्च सेवनात् तो इदानीं शक्तिपातः अत्र एकः प्रश्नः भवति शक्तिः ऊर्ध्वं गच्छति शक्तिरुन्नयः भवति तन्धीराः कवयः उन्नयन्ति तो आगमेषु शक्तिपातः शक्तिर्निपातः कथं भवति इति पार्वती पृच्छति परमेश्वरं तस्य उत्तरम् अत्र दीयते तो शक्तिपाते कश्चित् निमित्तता नास्ति किन्तु यस्मिन् यस्य शक्तिपातः यस्य शक्तिपातः भवति तस्य कश्चित् अर्हता पात्रता भवितव्या तस्य पात्रता तेन रागक्षयात् कर्म साम्यात् सुकृतगौरवात् शक्तिपातस्य योग्यता रागस्य क्षयात् भङ्ग्यात् द्वेषस्य विक्षयात् रागद्वेषयोरभावात् कर्म साम्यात् कर्म साम्यः भवति श्रीधर जी किं केशवन महाभागा कर्म साम्यम भवति अपुण्य पुण्यो परमे यम पुनर्भव निर्भराः शांता सन्यासिनो यान्ति तस्मै मोक्षात्मने नमः पुण्य पापयोः समरसी भाव तद्भवति कर्म साम्यम तति कर्म काम्य साम्यात् सुकृत गौरवात् सुकृत गौरवः यस्य पुण्यम अतिशेरते तस्य गौरवात् मलपाकात् पाकः अत्र भवति कषायादीनां परिपाकः मलपाकः आणव और आणव मायीय कार्मण मलानां पाकात् संस्कारात् अपाकरणात् सुहृद योगः भवति कश्चित् सुहृद सज्जनः यः मित्रः धर्ममित्रः यः सत्पथे कस्मैचित् योग्यतरं विद्वांसं प्रापयेत् परिचाययेत स भवति सुहृद्योगः भक्तेर्भावाच्च सेवनात् भक्तिः परमेश्वरे भक्तिः और भावपूर्वकं परमेश्वरस्य सेवनात् सेवया लिंग विग्रहादीनां सेवया तद्रूपाणां महात्मनां योगिनां वा सेवया अभ्यासाद् वासनोद्भेदात् संस्कार परिपाकतः अभ्यासात् तत्र नादश्रवणाद्यभ्यासः विमर्शात् आत्मविमर्शात् वासनोद्भेदात् वासनायाः यत् वासना बहिर्मुखतया बहिः चक्षुर किं विषेन्द्रिय सन्निकर्षजन्य प्रतीतिं प्रति यत् वृत्तीनां प्रवाहः भवति ततः निरुद्ध्य अवहित कर्णेन्द्रिय संचारवान् भूत्वा ततः तस्य वासनायाः वेदः क्रियते यतो हि पुनः वृत्तयः बहिर्मुखाः न भवेयुः वासनोद्भेदात् संस्कारस्य परिपाकतः संस्कारः दीक्षा यत्र निष्ठा
यादृशी भवति तस्य परिपाकः दृढभूमि इत्यस्मिन् अवस्थितिः। मिथ्याज्ञानक्षयात् कर्म मिथ्याज्ञानं भवति यत् मोक्षादिषु प्रतीपं तर्काभ्यासः शुष्कतर्क तत्र आसीत् कस्मिन् त्रिपुरारहस्ये शुष्कतर्क और खंडनमंडनादि परस्य मिथ्याज्ञानस्य यद्वा विपर्याय ज्ञानस्य शास्त्र और आगम विरुद्धस्य ज्ञानस्य क्षयात् अत्र भवति संसारः भवति संसारित्वं तदबोधात् संसारित्वम् इति परिभाषा अस्य पदस्य परिभाषायां क्षेमराजः लिखति संसारित्वं भवति ये अन्यथा ये तर्कशङ्कुकीलितत्वं कीलितं संसारित्वम् अन्यथा ग्रहः भवति यथा गुरोर्मुखात् शास्त्रात् और स्वानुभवात् यद् न निश्चितं स्वानुभावात् यत् निश्चीयते तद्विपरीतं मिथ्याज्ञानं तस्य क्षयात् कर्मसन्न्यासात् कर्मसन्न्यासः भवति आदौ भवति निषिद्धानां तदनन्तरं भवति काम्यानां तदनन्तरं भवति सर्वेषामेव कर्मणां सन्न्यासः। मिथ्याज्ञानक्षयात् कर्मसन्न्यासात् काम्यविच्युतेः काम्यप्रयोगात् यदानीं विच्युतिः भवति ततः उपरतिर्भवति साम्यात् चित्तस्य चित्ते यदा साम्यावस्था भवति नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु इत्येव अत्र चित्तसाम्यं साम्यात् चित्तस्य सा शक्तिः पतति इति तदुच्यते। तदानीं शक्तिपातः भवति अर्थात् शक्तिः परमेश्वरस्य गुरोः सकाशात् शिष्ये शक्तिः पतति इत्येव शक्तिपातः। तदसन्ननु तत्रापि निमित्तान्तरमार्गणात् अनवस्थातिप्रसंगा संभवा भावयोगतः अन्योन्याश्रयनिःश्रेणी चक्रकाद्युपपाततः अस्मिंस्तु पक्षे सर्वेषां प्रवादानामपि स्थितिः युक्ता सर्वं सहे पक्षे न किंचित् किल दुष्यति। तो तस्य शक्तिपातः एवं भवति एभ्यः गुणेभ्यः येषां गुणानाम् आसादनात् शक्तिपाते योग्यता समायाति। तदसन्ननु तत्रापि निमित्तान्तरमार्गणात् तो येषु तदनन्तर येषु असत्सु अपि अनवस्था अतिप्रसंगसंभवा भावयोगतः अन्योन्याश्रयश्रेणी चक्रका निःश्रेणी अन्योन्याश्रय निःश्रेणी चक्रकाद्युपपाततः तत्र अनवस्थित अतिप्रसंगः किं भवति तदसत् ननु तत्रापि निमित्तान्तरमार्गणात् एवं असति अपि तस्य निमित्तान्तरं भविष्यति। अनवस्थातिप्रसंगसंभवात् तत्र अनवस्था प्रसंगः भविष्यति। यदा शक्तिपातस्य योग्यताया असति शक्तिपातः न भवति असति शक्तिपाते भूय एव योग्यता न भवति एवं शक्तिपातस्य योग्यताया असति शक्तिपातः न भवति तत्र अतिप्रसंगः अन्योन्याश्रयादि चक्रकदोषकः अन्यो चक्रापत्तिदोषः तत्र समायाति। अस्मिंस्तु पक्षे सर्वेषां प्रवादानामपि स्थितिः युक्ता सर्वं सहे पक्षे न किंचित् किल दुष्यति। किन्तु अस्मिन् पक्षे यत्र शक्तिपात परमेश्वर प्रसादनात् एभ्यः गुणेभ्यः तत्र युक्ता सर्वं सहे पक्षे अस्य सर्वं सह परमाद्वैतपक्षः सर्वं सह भवति। अतः अस्मिन् द्वैतमपि सह्यते अद्वैतमपि सह्यते द्वैताद्वैतमपि सह्यते न किंचित् किल दुष्यते। तत्र दूषणं चक्रापत्तिः अन्योन्याश्रयत्व किमपि तत्र दूषणं नैव समायाति। युक्तिः सुधीभिः स्वयमेव तत्र शक्येत संयोजयितुं ततो न पृथक्तया योजनमुक्तमत्र यद्ग्रन्थतो विस्तर एष मिथ्या। तो सुधीभिः स्वयमेव तत्र युक्तिः स्वयमेव तत्र संयोजयितुं शक्यते। अतः युक्तिः यत्र उपायाः ततो न पृथक्तया योजनमुत्रमत्र ग्रन्थविस्तरभयात्मया पृथक्तया
तत्तत् मंद मध्य और उत्तमाधिकारिणां कृते यत् नवविध शक्तिपाते केन कस्य कृते कीदृशः शक्तिपातः किमर्थं च भवति तस्य अस्यैव शक्तिपत्ता निर्निमित्ता तत्र परमेश्वरस्य इच्छा एव तत्र निमित्तम् अन्यत् किमपि नहि तत्सर्वं स्वयं ग्रन्थतो विस्तरतः यद् ग्रन्थतो विस्तरेयेषं यदि ग्रन्थतः अस्य विस्तारः क्रियते तत्सर्वं मृषावादः भविष्यति यतो हि तत्सर्वं एतावत् यत्किमपि प्रोक्तं तत्सर्वं स्वानुभूतैकवेद्यं रहस्यं वर्तते उपजगमुरतो नपेक्षिणी शिवशक्तिं न च तां विना भवेत् अपवर्गपदं यतो मुधा परशास्त्रेषु विमोक्षसङ्कथा उपजगमुः अतः अनपेक्षिणीं शिवशक्तिं न च तां विना भवेत् अपवर्गपदं शिवशक्तिं अनपेक्षिणीं शिवशक्तिं विना न भवेत् यतो मुग्धा परशास्त्रेषु विमोक्षसङ्कथा शक्तिपात समये विचारणं प्राप्तमीश न करोति कर्हिचित् अत्र तिलकं मन्ये वर्तते श्रीमद् उत्पल गुरुर्निरूपयत् तत्र तत्र निजशास्त्रमीदृशम् परशास्त्रेषु मुधा परशास्त्रेषु विमोक्षस्य वार्ता अपि न भवति शक्तिपात समये विचारणं प्राप्तम् ईशः तत् न करोति कर्हिचित् न करोति इति शक्तिपात समये यतो हि ईश्वरः विचारः न करोति अतएव विचार प्रमुखेषु विचारपरेषु शास्त्रेषु विमोक्षस्य कथा तत् न भवति संगतं नास्ति श्रीमद् इहापि गुरोस्तु मौनं व्याख्यानम् श्रीमद् उत्पल गुरुर्निरूपयत् तत्र तत्र निजशास्त्र ईदृशम् निजशास्त्रे उत्पलदेवाचार्यः ईश्वर प्रतिविज्ञायां तत्र तत्र बहुषु स्थानेषु एवं निरूपितवान् तस्यैव हि प्रसादेन भक्तिरुत्पद्यते नृणां तस्य परमेश्वरस्य प्रसादेन नृणां भक्तिरुत्पद्यते यया यान्ति परां सिद्धिं तद्भावगतमानसाः तो तस्य तद्भावगतमानसाः आत्मनः शिवेन ऐक्यं परामृष्टुं येषां मनः ते परां सिद्धिं प्राप्नुवन्ति भक्तिवशात् भक्त्यातिशयेन इत्थं पुराणशास्त्रादौ शक्ति सा पारमेश्वरी निरपेक्षैव कथिता सापेक्षत्वे हि अनीशता अतएव पुरा पारमेश्वरी शक्ति निरपेक्षा यथा निरपेक्षा रव अन्य स्वातंत्र्य शक्ति पुराणशास्त्रादौ परमेश्वरस्य शक्ति निरपेक्षा अन्य कस्यापि अपेक्षां विना एव वर्तमानाः इति पुराणशास्त्रादौ निरूपितम् यदि सापेक्षत्वे यदि सा शक्तिः कश्चित् अपेक्षा स्यात् तस्य शक्तेः तस्य परमेश्वरस्य एव अनीश्वरत्वं प्रसज्येत स्पष्टं भवति न वा क्यों जी सतीशा जी ना ये केवी कृष्णन जी केवलं भेदवाद्यन्ध आन्ध्यस्थगित अलस दृष्टिभिः दुःसमर्थत्वमेतस्य नियमेन पर्यालोच्य अनिशं कर्म मलसाम्य प्रपाकतः इत्यादि हेतुजालेषु वृथात्मा परिखेद्यते तत्र हेतुजालं भवति हेतुजालं न्यायेन प्रतिज्ञा हेतु उदाहरण इत्यादि हेतुजालेन आत्मा वृथा परिखिद्यते तो कथं भवति केवलं भेदवादी अंध्य भेदवाद रूपी कुदृष्टिः आंध्यं भवति तेन भेदवाद रूपी आंध्येन येषां दृष्टिः स्थगिता अलसा च तेषां दुस्समर्थत्वं यथा काचकामलादिभिः दृष्टिः सम्यक् दर्शनं न भवति रूपस्य ग्रहणं न भवति एवं सत्यवस्तोः ग्रहणं
भेदवादरूपो अंधकारेण आंध्येन न भवति। दुस्समर्थत्वमेतस्याः नियमेन क्वचित् स्थितेः। तो नियमेन एतस्याः दुस्समर्थत्वं नियमेन क्वचित् स्थितेः पर्यालोच्य अनिशं कर्ममल साम्य प्रपाकत। इदानीं कर्मणां साम्यत्वं मलानां पाकः यदानीं सम्यक् भवति तदानीं पर्यालोच्य अनिशम् अहर्निशं पर्यालोच्य तत् सिद्ध्यति स्थितेः। और हेतुजालेषु ये प्रसक्ताः ते वृथा आत्मा परिखेद्यते। न तर्केण किं किं प्रोक्तं, न तर्केण मतिरापनेया। अन्यत्रापि वर्ते, अन्यत्र वर्तते अतर्क्या खलु ये भावा न तांस्तर्केण योजयेत्। स्वसंविदाकारः सप्रकाशात्मनः स्वात्मा भेदेन अभ्युपगमः भवति केवलं स्वानुभवैकवेद्यः। तत्र ये केवलं हेतुजाले स्थिताः तेभ्यः स्वात्मा वृथा एव खिद्यते। तत्तेषां नोपकाराय कुशकाशावलम्बनं, कुशकाश इत्यादि अवलम्बनं तेषाम् उपकाराय न भवति। कुशकाशावलम्बनं भवति कुशकाशे यथा कश्चित् सामर्थ्यं दुर्बलं भवति तत् तस्य यदि कश्चित् वृक्षस्य अवलम्बनं भवति लता इत्यादीनां, यद्वा कुशकाशः तु तं गृहीत्वा कश्चित् तस्य किमपि अवलम्बनं लता इत्यादीनां तस्य निपतन् जनस्य स्खलितस्य तदवलम्बनं न भवति कुशकाशादीनां। तस्मात् स एव तादृक्ष स्वस्वातन्त्र्योपरुम्यतः तदा तथा तथेत्यादि विचित्रेणावभासते तदित्थं सर्वदृष्टीनाम् अत्रैव परमेश्वरे। तस्मात् तो ये पुरा यत् ये हेतुजाल इत्यादिषु यत् तत् वृथा जनः खिद्यते तस्य हेतुजाल रूपी कुशकाशानाम् अवलम्बनेन किमपि न भविष्यति। वृक्षादि भित्ति कुड्यादि अवलम्बनेन स तु सुखं स्थातुं शक्नोति, वरं तिष्ठेत, किन्तु कुशकाशादीन् गृहीत्वा तस्य स्थितिर्न भवति। तस्मात् स एव तादृक्ष स्वस्वातन्त्र्योपबृम्यता। पुरा प्रोक्तं यदि स्वातन्त्र्यं न भविष्यति तत्र किं तस्य ईश्वरत्वम् एव न स्यात्, अनीशत्वं प्रसज्येत। तदा तदा तथेत्यादि वैचित्रेणावभासते तदित्थं सर्वदृष्टीनाम् अत्रैव परमेश्वरे अनुप्रवेश इत्यन्नैरलं वा युक्तिडम्बरैः तदित्थं देवदेवेन स्वरूपं इहोदितं प्रत्यक्षं तत्र तन्मानं सर्वमानधुरोद्धुरम् एकमेवेदृशं मानम् इति केचित् प्रपेदिरे। धूमादग्निरिति प्रायस्तस्यैव एतद्विजृम्भितं यथा घटस्य पूर्वांशदृष्टैकपरिनिष्ठितः माता स्फुटाकारा तावदर्थावलेहिनीं स्फुटामेव मतिं मत्वा प्रत्यक्षत्वं प्रपद्यते। अच्छा, अत्र तादृशे तदित्थं सर्वदृष्टीनाम् अत्रैव परमेश्वरे अनुप्रवेशः। यतो हि स एव परमेश्वरः तत्तद्रूपेण अवभासते। तो तत्तत् रूपेण तत् अन्यथा प्रति सर्वेषां दृष्टीनां अन्यथा दृष्टीनाम् और सिद्धांत ये सुदृष्टीनां कुदृष्टीनाम् अपि अत्रैव परमेश्वरे अनुप्रवेशः भवति। अत्र अस्मदादीनां शास्त्रे परमेश्वरस्य भवति भगवतः विश्वेश्वरस्य नास्तिक आस्तिक दर्शनीनां नास्तिकपञ्चदर्शन्याः आस्तिकखडदर्शन्याः कर्तृत्वं भगवतः विश्वेश्वरस्यैव। अतएव भगवतः विश्वेश्वरस्य बहिर्भूतं किं नास्तिकत्वं नास्तिक्यम् अपि नास्ति। सर्वदृष्टीनां कुदृष्टीनां सुदृष्टीनां वा अस्मिन् परमेश्वरे अत्रैव परमेश्वरे अनुप्रवेशः भवति इति मत्वा इति अन्यैर अलं वा युक्तिडम्बरैः। तो ये तर्केण जनैः किं स्थापयितुं शक्यते। तदित्थं देवदेवेन स्वस्वरूपं विहोदितं
प्रत्यक्षं तत्र तन्मानं सर्वमानधुरोद्धुरं। तो परमेश्वरेण देवदेवेन इत्थं यत् स्वस्वरूपं प्रोक्तं परमेश्वरेण यदा अस्मिन् अध्यक्ष्यामः ओम नमो अहमर्थाय, ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने प्रत्यक्षं तत्र तन्मानं सर्वमानधुरोद्धुरम् एकमेवेदृशं मानम् इति केचित् प्रपेदिरे। तो प्रत्यक्षं तत्र तन्मानं सर्वमानधुरोद्धुरं सर्वमानानां मानस्य धुरेः उद्धरं धुरेरपि यद् उद्धरं धुरः तत्र मानधुरन्धरः सर्वमानं प्रत्यक्षम् एकमेवेदृशं मानम् इति केचित् प्रपेदिरे। चार्वाकाणाम् एकैव मानं भवति प्रत्यक्षं। चार्वाकाणां प्रत्यक्षमेव मानं भवति। धूमादग्निरिति प्रायस्तस्यैवेतद्विजृम्भितं तथा घटस्य पूर्वांशदृष्टैकपरिनिष्ठितः माता स्फुटा स्फुटाकार तावदर्थावलेहिनीं स्फुटामेव मतिं मत्वा प्रत्यक्षत्वं प्रपद्यते। तो स्फुटामेव मतिं मत्वा मतिः स्फुटं भवति, यत्र स्फुटतया अर्थस्य ग्रहणं भवति तदेव तस्यैव ग्रहणं भवति। और धूमादग्निरिति प्रायः तस्यैव एतद् विजृम्भितं तत्र धूमस्य प्रत्यक्षत्वे सति एव अग्निरनुमानं भवति। यथा घटस्य पूर्वांशदृष्टैकपरिकल्पितः घटस्य पूर्वांशः यत् पुरा क्वचित् घटस्थाने पृथुबुधन्याकारः खरपरद्वयसंयोगनिर्मितं घटम् इति पुरा क्वचित् अंशरूपेण मृत्तिका इत्यादि रूपेण दृष्टः। तद्वत् घटे प्रत्यक्षे सति अपि घटे तद्घटः अयं घटः इति प्रत्यक्षं भवति। माता स्फुटा स्फुटाकारता तावदर्थावलेहिनी माता स्फुटा स्फुटाकार स्फुटाकारता अर्थावलेहिनीम् अर्थं स्पृशन्ती या स्फुटामेव मतिं त्यक्त्वा प्रत्यक्षत्वं प्रपद्यते। मातुः प्रमाता प्रत्यक्षत्वं स्फुटां ये कच्चित् स्फुटामती भवति पुरा अग्रे किञ्चित् वर्तते इति प्रत्ययः भवति, तद् भवति अस्फुटम्। अयं घटः किञ्चित् अस्ति इति प्रत्ययः पुरा भवति, तदनन्तरं भवति अयं घटः। आदौ अयं घटः तदनन्तरं तद्घटस्तद्घटः इति प्रमा भवति। तो माता साधारणतया लोकरूढ्या माता स्फुटां मतिं स्वीकरोति। किञ्चिदस्ति इति मतिं न स्वीकरोति। घटः यदानीं निश्चप्रचं घट एव इति यावत् यदानीं जानाति तदानीं स तं प्रत्ययति। तो सर्वो जनाः स्वभावतः एव प्रत्यक्षम् इच्छति। न चानुमानमन्त्यांशे संविदेकैव सा यतः धूमाध्यक्षप्रतीत्यन्तर्निविष्टाग्निप्रथा यथा। तो अनुमानम् अन्त्यांशे बौद्धादि नैयायिकानां च ते अनुमानिकाः भवन्ति। तो अनुमानम् अन्त्यांशे संविदेकैव सा यतः अनुमानस्य अन्त्यांशे एक एव संविदः वर्तते। धूमाध्यक्ष वह्नेः प्रतीतेर अन्तः निविष्टा अग्निप्रथा यथा। तस्य अन्ते यत्र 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 धूमः तत्र तत्र वह्निः इति अनुमाने अंतर्धूमे अंतर्निविष्टा अग्निः अग्निर्प्रथा भवति। एकैव तावदर्थांश लेहिनी जायते मति एकैव मतिः अर्थांशावलेहिनी मतिः उत्पद्यते। तावत्यंशे अर्थांशे स्फुटाकारा प्रत्यक्षम् इति भाष्यताम्। तो अर्थांशे या मतिर्भवति सा एव प्रत्यक्षम् इति मतिः भवितव्य। यथा रत्नादिवैचित्र्यं तथा संस्कार संस्थितेः नेत्रात्म मानसालोक विषयादिषु संवितिः। यथा रत्नवैचित्र्यं तथा संस्कार संस्थिते रत्नादिवैचित्र्यं हीरकरत्नं वैडूर्यात् भिन्नं वैडूर्यम् इंद्रनीलात् भिन्नं इंद्रनीलः
इन्द्रनीलः मुक्तारत्नात् भिन्नम् एवं रत्नादि वैचित्र्यं यद्भवति तथा संस्कारसंस्थिते तथैव संस्काराणामपि वैचित्र्यं भवति। नेत्रात्म मनसालोक विषयादिषु संविधिः। तो सा संविधि तस्य संस्कारेषु वैचित्र्यं कथं स्थितं भवति। नेत्रे आत्मनि मनसि आलोके प्रकाश दीपादि आलोके मेये घटादिषु और संविदे तत्र वैचित्र्यं भवति। प्रत्यक्षमेव संवित्तौ स्फुटत्वेनावभासते तथा तथा विधव्याप्तिः धाम संस्कार संस्थिते अन्ते तथैव सा वित्तिर्धूमाग्न्याकार रूपिणी यथा च दृढ़ संस्कारा सोल्लेखाः सपदि स्वयं रत्नादि तत्त्वं पश्यन्ति विघ्नान्तरतिरोहितः तथा बुभुक्षितात्मानं शीघ्रमेवाति निश्चितम् अन्नादि गृह्यते भोक्तुं व्याप्त्याद्यव्यवधानतः येन प्रत्यक्तमेव स्याद् यदाहु परिकल्पनम्। तत्र पुरा यत् प्रोक्तं तत्र तर्कादि अस्य गतिः अत्र नास्ति। पुरा प्रोक्तमासीत् किमासीत् सर्व वैचित्र्येण तस्मात् हेतुजालेषु वृथात्मा परिखेद्यते। तत्र हेतुजालस्य व्यावर्तनाय प्रत्यक्षादिषु प्रत्यक्षं यद् भवति तस्यैव अत्र प्रत्यक्षं च तत्र तन्मानं नव्यन्याये अनुमानं प्रत्यक्षे पर्यवसेयं भवति। अत्र नव्यन्यायदृशा अपि अन्यत् खण्डितं न चानुमानमन्त्याशे संविदेवयतः एकैव तावदर्धांश लेहिनी जायते मति। तो लेहिनी मतिः अर्थांश लेहिनी मति एका एव भवति। एवं अर्थांशे जायते मति। क्षणापचारं किञ्चित् एतावता तर्कस्य हेतुवादस्य स्वानुभूतैकवेद्ये परमेश्वरे हेतुवादस्य तर्कादीनाम् अकिंचित्करत्वं प्रतिपादितम्। तो शक्तिपातादिभिः परमेश्वरः स्वयं स्वात्मानं ज्ञापयति। तत्र न्यायेन व्याकरणेन वा किमपि न स्थापनीयं किमपि न साधनीयं। तत्सर्वं केवलं किं भविष्यति खेदमात्रं स्यात्। इहापि वर्तते न तत्र वाग्गच्छति न मनो न विदमो न विजानीमो इत्यादि वाक्यानि वेदान्तशास्त्रेपि बहूनि सन्ति। अजय अग्रे पठ्यताम्। प्रश्नमावाग आचार्य एतावता विरमामः। अद्य किञ्चित् पूजा भविष्यति कृष्णाष्टम्याम्। ओम श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं पटुकत्रयं पदयुगं दूतीक्रमं मण्डलं
वीरांध्वश्च चतुष्कशनवकं वीरावली पंचकं श्रीमनमालिनी मंत्रराज सहितं वंदे गुरुर्मण्डलम्। किंचित ये अवलोक्यते शिवार्कमणि दीपिका। कृष्णन जी, दिवाकर जी, पंचदश फलानि यावत्। जी जी स्वामी। ओम नमः प्रणवार्थाय शुद्ध लोकान ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने। अत्र वादिना ये क्वदितमासीत् अस्माभिः। अत्र जगतो जन्मादिकं ब्रह्मणो लक्षणतया संभवति न वा इति संदेहः। विचारे संदेहे सति एव विचारः भवति। फलत्वात् किं तत्र विचारः कथं भवति? संदेहाच्च फलावाप्ते। संदेहे सति और फलावाप्ते सति अस्य तद्निष्ठस्य मोक्षोपदेशात् इत्यादि मोक्षफलस्य श्रुतत्वात् संदेहात्। किन्तु अत्र संदेहः किं भवति? अत्र संदेहः किञ्चित् अन्यथा परिभाषितः। जगतो जन्मादिकं ब्रह्मणो लक्षणतया संभवति न वा इति अत्र संदेहः। संदेहः कीदृशः? जन्मादिकम् इत्यादि एवमादौ पूर्वपक्षविषये प्राप्ते ब्रूम इत्यन्तेन अतन्निष्ठत्वेन तल्लक्षणत्वासम्भवं तावद् परिहरति यद्यप्यपीति। यद्यपि संदेहः किं? जन्मादिकं ब्रह्मणो लक्षणतया संभवति न वा इति संदेहः। न संभवति संबंधाभावात्। तो जन्मादीनां ब्रह्मणि संबंधः नास्ति, न संभवति। केषाञ्चित् मते जगज्जन्मादि हेतुः सदादिविशिष्टः ब्रह्म एव न भवति। ये काचित् एकजीववाद प्रक्रियायां सदादिविशिष्टः जगज्जन्म हेतुः ब्रह्म एव न भवति। कार्यब्रह्मवानेनापि स्वीकृतं तत् कार्यब्रह्म एव तावत्। तो सम्बन्धाभावात् न संभवति। ब्रह्मणो लक्षणं किंच आनंदो ब्रह्मेति व्यजानाद इत्यानन्दस्य जगज्जन्मादिकं लक्षणं पर्यवस्यति। किन्तु सम्बन्धाभावात् यदि न भवति, किन्तु तत्र आनंदो ब्रह्मेति व्यजानाद इत्यानन्दस्य जगज्जन्मादिलक्षणं पर्यवस्यति। आनंदो ब्रह्मेति व्याजानात् वाक्यं वर्तते। आनन्दाध्येव खलु इमानि भूतानि जायन्ते इत्यपि वाक्यं वर्तते। तो यत् आनंदो ब्रह्मेति व्यजानात्, यः आनंदो ब्रह्म इति यः आनन्दः ब्रह्मत्वेन ज्ञातं तस्मादेव आनन्दात्, तस्मात् वा अस्मात् किं तस्मादेव आनन्दात् जगत् जायते। सदैव आनन्दः जगज्जन्मादि हेतुः। अन्यत्र च सदैव सौम्यदमग्रे आसीत् इति ततो जगत् कारणत्वम् अवगम्यते। तो सत्यं ज्ञानम् अत्र अनन्तम् आनन्दम् एक एव, अनन्तमेव आनन्दम्। अपरत्र यदा तमस्तन्न दिवा सकल पूर्वभावी ब्रह्मेति विज्ञायते न दिवा न रात्रिर्न सन्न चासन् न शिव एव केवल। अन्यापि अत्र श्रुतिः उदाह्रियते। यदा तमः तत् न दिवा रात्रिः न आसीत्, न तु सदासीत्, न तु असन्नासीत्,
तदानीं केवल एक शिव एव आसीत्। तो एवं बहुभिः श्रुतिवाक्येभ्यः एवं ज्ञायते यत् अस्ति सम्बन्धः जगन्जनमादिकं ब्रह्मणः लक्षणतया सम्भवति। तत्र सम्बन्धाभावः यद् हेतुः प्रोक्तं तत् तत्र निरस्तम्। अपरत्र च यदा तमस्तन्न दिवान रात्रिः सकलपूर्वभावी ब्रह्म इति विज्ञायते। अत्र आनन्दादीनां ब्रह्मत्वे विकल्पो वा समुच्चयो वा शंका भवति। आनन्दं ब्रह्मेति व्यजानात् आनन्दो ब्रह्मेति व्यजानात् आनन्दादीनां ब्रह्मत्वे मनो ब्रह्मेति व्यजानात् प्राणो ब्रह्मेति व्यजानात् इत्यादिवत् तत्र एतेषां ब्रह्मत्वे विकल्पः समुच्चयः वा। विकल्पे सति श्रुतहान्य आदि दोष प्रसंगः अव्यवस्था च एकस्यैव ब्रह्मणः ब्रह्मत्वे विकल्पे सति जगज्जन्मादि हेतुत्वं नानासु प्रसक्ष्यति अनेकेषु भविष्यति अनेक कर्तृत्व प्रसंगः। व्यवस्थित विकल्पेपि एकः विकल्पे श्रुतहानि आदि दोष प्रसंगः। श्रुतहानि अश्रुतकल्पन दोषः कल्पना नाम दोषः भविष्यति। दोष प्रसंगः अव्यवस्था अपि भविष्यति। केवल विकल्पे अव्यवस्थित विकल्पे व्यवस्थित विकल्पेपि ब्रह्मा अनेकत्व प्रसंगः व्यवस्थित विकल्पेपि ब्रह्मणः अनेकत्व प्रसंगः भविष्यति। यदि आनन्दादीनां समुच्चयः नाम विकल्पः एतेषां यदि आनन्दादीनां ब्रह्मत्वे विकल्पः यदि स्वीकुर्यात् तो विकल्प पक्षेपि और व्यवस्थित विकल्प पक्षेपि उभयत्र ये दोषः समायात्। स्पष्टं जातम्? अच्छा, उच्चैः मम वार्ता सम्यक् श्रूयते भवता? अच्छा, श्रुति स्वामीजी। तो भवतां ध्वनिः न आयात्। हाँ, मम ध्वनि आयते न? हाँ, दिवाकर महाभाग जी स्वामी चरणं। मम ध्वनि सम्यक् श्रूयते? सम्यक्। विकल्पे तो अनेक ब्रह्मानेकत्व प्रसंगः व्यवस्थित विकल्पेपि और केवल अव्यवस्थित विकल्पे श्रुतहान्यादि दोषः। समुच्चय पक्षे तेषां धर्मरूपत्वात् निखिल जगन्जनमानोपाय ज्ञान विशेष विशिष्ट ब्रह्मत्वा संभवः। यदि अन्नमयादीनां सर्वेषां समुच्चये धर्मरूपत्वात् निखिल जगत निर्माण उपाय ज्ञान विशेष विशिष्ट ब्रह्मत्वा संभवः। अपि च मायां तु प्रकृतिं विद्यादिति श्रुतिर मायाया अचेतनाय जगत्कारणत्वम् अविधत्ते तदेव युक्तम्। ब्रह्मणो ज्ञानरूपस्य जगत्कारणत्वे तस्य विकारापत्या निष्कलं निष्क्रियं शान्तम् इत्यादि श्रुतिभंग प्रसंगः। तो विकल्पे अव्यवस्थित विकल्पे व्यवस्थित विकल्पे तो ब्रह्मनानात्व प्रसंगः। समुच्चय पक्षे कः दोषः? धर्मरूपत्वात् तेषां नाम अन्नमयादीनां धर्मरूपत्वात् निखिल जगद निर्माणोपाय ज्ञान विशेष विशिष्ट ब्रह्मत्वा संभवः। जगद निर्माण उपाय यद् ज्ञानं भवति तेन विशेष ज्ञानेन विशिष्ट ब्रह्मणः अन्नमयादिषु तन्न संभवति। अपि च मायां तु प्रकृतिं विद्यात् इति श्रुतिः मायाया अचेतनाय जगत्कारणत्वम् अविधत्ते। कथं? तदेव युक्तम्। मायाया अचेतनाय जगत्कारणत्वम् अविधत्ते मायायाः एव जगत्कारणम् अविधत्ते तच्च युक्तं। ब्रह्मणो ज्ञानरूपस्य ये मायां तु प्रकृतिं विद्धि मायिनं तु महेश्वरं ये इत्यपि मन्ये श्वेताश्वतरश्रुतिः एव वर्तते। ब्रह्मणो ज्ञानरूपस्य
जगत्कारणत्वे तस्य विकारापत्या निष्कलं निष्क्रियं शान्तम् इत्यादि श्रुतिभङ्गप्रसङ्गः यदि मायायाः जगत्कारणत्वं न स्वीकुर्यात् तत्स्थाने ब्रह्मणः जगत्कारणत्वं स्वीकुर्यात् तर्हि किं स्यात्? ज्ञानरूपस्य ब्रह्मणः जगत्कारणत्वे ब्रह्मणि विकारत्वम् आयाति। ब्रह्मणे विकारः प्रसज्यते। ब्रह्म केचन ब्रह्म परिणामवादिनः अपि सन्ति, शान्त ब्रह्म परिणामवादिनः ते इदानीं न सन्ति। तेषां केवलं केचित्सु शास्त्रेषु तेषां खण्डनम् एव तावत् उपलभ्यते। ब्रह्मणो ज्ञानरूपस्य जगत्कारणत्वे तस्य विकारापत्या निष्कलं निष्क्रियं शान्तं, किन्तु श्रुतिः कथयति ब्रह्म निष्कलं निष्क्रियं शान्तम्, अत्र विकारित्वं कथम् आगतः, कुतस्मात् आयाति? तत्र इत्यादि श्रुतिभङ्गप्रसङ्गः। निष्कलं निष्क्रियं शान्तं द्वन्द्वातीतं निरञ्जनम् इत्यादि श्रुतीनां व्याकोपः स्यात्। अतः सर्वदापि ब्रह्मणो जगत्कारणत्वादिलक्षणम् अविधातुम् अशक्यम् इत्येवमादौ पूर्वपक्षविक्षेपे प्राप्ते ब्रूमः। पूर्वपक्षस्य विक्षेपः पूर्वपक्षस्य अत्र पूर्वपक्षस्य सन्तोषः किमस्ति? ब्रह्मणः जगत्कारणत्वादिलक्षणम् अविधातुं न शक्यते, अतएव ब्रह्मविचारः न कर्तव्यम्। सन्देहः किमस्ति? जगज्जन्मादिकं ब्रह्मणो लक्षणतया संभवति न वा इति सन्देहः। यदि न संभवति तत्र हेतुः सम्बन्धाभावः। हेतुना ब्रह्म जगतः कारणं जगज्जन्मादि हेतुः नास्ति इति पूर्वपक्षेण प्रतिपादितम् आसीत्। ते अत्र प्रत्याचष्टा। कुहासम् अच्छा, मायां तु प्रकृतिं विद्धि। ये अस्माभिः केवलं भाष्यमात्रम् एतावता परिशील्यते। अस्य शिवार्कमणिदीपिका श्वः अध्येष्यामः। अपि च मायां तु प्रकृतिं विद्यात् इति श्रुतिः मायाया चेतनाय जगत्कारणत्वं विधत्ते तदेव युक्तं। ब्रह्मणो ज्ञानरूपस्य जगत्कारणत्वे तस्य विकारापत्या निष्क्रियं तत्र विकारहेतु श्रुतिभङ्गप्रसङ्गात् विकारत्वं ब्रह्मणः न स्वयमेव निरस्यते। मायां प्रकृतिं विद्धि, मायां तु प्रकृतिं विद्धि इत्यस्यैव अत्र श्लिष्टतरत्वम् इति स्वीक्रियते भाष्यकारेण श्रीकण्ठाचार्येण। अतः सर्वथा ब्रह्मणो जगत्कारणत्वादिलक्षणम् अविधातुम् अशक्यम् इत्येवमादौ पूर्वपक्षविक्षेपे प्राप्ते ब्रूमः। पूर्वपक्षेण यत् अत्र प्रत्याक्षिप्तं यत् जगत्कारणत्वादिलक्षणं ब्रह्मणि न सन्ति। कथं न सन्ति? सम्बन्धाभावात्। तो पूर्वपक्षेण यत् अत्र प्रत्याक्षिप्तं तस्य समाधानम् अग्रे भवति। यद्यपि जन्मादिर्जगदनिष्ठत्वेन ब्रह्मणि असम्बन्धः, तो जन्मादीनि ब्रह्मणि जन्मादीनां संभवः ब्रह्मणि तो न भवति। भवति वा? न भवति। ब्रह्मणि सम्बन्धाभावः यावत् वयमपि स्वीकुर्मः। यद्यपि जन्मादिर्जगन्निष्ठत्वेन ब्रह्मण्यसम्बन्धः, तथापि ताटस्थ्येन लक्षणत्वं युज्यते। अत्र साक्षात् ब्रह्मणि जगज्जन्मादि हेतुत्वं नास्ति, किन्तु ताटस्थ्येन लक्षणत्वं युज्यते। यत् सर्वज्ञत्वादि विशिष्टम् अष्टाविधानाधिकरणं शिवत्वं, हि अष्टाविधानाधिकरणं शिवत्वं तदेव जगत्कारणं ब्रह्म इत्युच्यते। सर्वज्ञत्वादि विशिष्टम् अष्टाविधानकरणं मन्ये अत्र भवः शर्वः रुद्रः इत्यादि वा। यतो कालिदासस्य किं तत्र नान्दी मङ्गलाचरणं किमस्ति? ताभिरष्टाभिरीशः इत्यन्तं। या सृष्टिः सृष्टुराद्या
वहति विधिहुतुं याहविर्या च होत्री याचहोत्री ये द्वे कारणं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वं यामाहुः सर्वबीजप्रकृतितृतीयाः प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नाभिः प्रत्यक्षाभिप्रपन्नाभिः हस्ताभिरष्टाभिरीशा इति प्रपन्नाभिः स्थाभिरष्टाभिरीशः ईश्वस्य अष्टमूर्तिः अत्र मन्ये अष्टाविधानाधिकरणं शिवत्वं तदेव जगत्कारणं ब्रह्म इति उच्यते। अस्माकं भाष्ये लिखितं विशिष्टस्य एव ब्रह्मणः विशिष्टस्य जगतः हेतुत्वं कारणत्वं विशिष्टस्य प्रपञ्चस्य कारणत्वं किञ्चित् अस्य एनं दृष्ट्वा शिवतत्त्वं जगत् तदेव जगत्कारणं ब्रह्म आनन्दादीनाम् अत्रैव धर्माणां पर्यवसानं भवति नयसि यत् सर्वज्ञत्वादिविशिष्टम् इत्यस्य अष्टाविधानाधिकरणं सो अष्टशब्देन बुद्धिलाघवात् तत्र यदिति शिवो निरतिशयबृहत्वशाली जगज्जन्मादि हेतुभावेन प्रकृतिलक्षणस्य विशिष्य विवक्षितम् अपि प्रयोजनं सम्भवति। बहुषु कारणत्वप्रतिपादकवाक्यानां मुख्यार्थासम्भवेन किञ्चित् विषयाणामेव तेषां मुख्यार्थपरत्वे वक्तव्ये किं विषयवाक्यानां तद्युक्तम् इति तत्र न्यायगवेषणायां शिवस्य पंचकृत्यकारित्वोपपादक सर्वज्ञत्वादिरूप षडंगप्रसिद्ध्या जन्मादिकारणत्व तदुपपादक प्रवृत्तिनिमित्तिक भवादिनामाष्टकं भवशर्वो रुद्रः किमस्ति दिवाकरजी भवशर्वो रुद्रः पशुपतिरधोग्रसमः तथा भीमेशानाविति यदविधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणीहिते नमस्योऽस्मि भवति। तो तत्र भवादिनामाष्टकम् भवः शर्वः रुद्रः पशुपतिः अघोरः क्वासीत् बहुषु कारणत्व प्रतिपादकवाक्यानां मुख्यार्थसम्भवेन किञ्चित् विषयाणामेव तेषां मुख्यार्थपरत्वे वक्तव्ये किं विषयवाक्यानां तद्युक्तम् इति तत्र न्यायगवेषणायां शिवस्य पंचकृत्यकारित्व उपपादक सर्वज्ञत्वादिरूप षडंगप्रसिद्ध्या ये षडंगप्रसिद्ध्या जन्मादिकारणत्व ये षडंगप्रसिद्धिः श्रुति षडलिंग इत्यादि भी प्रसिद्धि भविष्यति। अन्यत् किमपि वा षडंगप्रसिद्धिः श्रुति षडलिंग इव तावत् तत्र षडंगेन विपरीतम् इति मन्ये। जन्मादिकारणत्व तदुपपादक प्रवृत्तिनिमित्तक भवादिनामाष्टकाभिधेयत्व प्रसिद्ध्या च भवादिनामाष्टक अविधेयत्व प्रसिद्ध्या च तद्विषयाणाम् एव कारणवाक्यानां यथाश्रुतार्थपरत्वस्य न्याय्यत्वावधारणात् जगज्जन्मादिकारणत्वोपपादकगुणजातस्य तत् कृप्ततया तदाक्षेप अनपेक्षेण न तदाक्षेप अनपेक्षणेन बुद्धिलाघवात् जन्मादिकारणत्वादि प्रवृत्तिरिति इति प्रवृत्तिनिमित्तक नामाष्टक संयोगाच्च इत्याशयेन सर्वज्ञत्वादि विशिष्टा विधानाधिकरणम् इति विशेषण द्वयम् उपन्यस्तम्।
वस्य वाक्यं विषयः अत्र जगज्जनमः इत्यस्मादग्रे न च आकाशः इत्यादिषु अपादानविषय पंचादि वाक्यं विषयः इत्यस्य शिवार्कमणिदीपिका श्वः अध्यक्ष्यामः। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे। ओम नमो अहमर्धाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने परमात्मने। नारायण। नारायण। नमः।